श्री विष्णुरूपाय नमः शिवाय। गुरुभ्यो नमः। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुब्रह्मा गुरुविष्णु गुरुदेवो महेश्वरा गुरुसाक्षात् परब्रह्मा तस्मै श्रीगुरवे नमः। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो विद्ब्रह्मनिधये वासिष्ठाय नमो नमः। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलं। श्रुतिस्मृतिपुराणाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करम्। वागर्धाविव सम्पृक्तौ वागर्धप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमशिवौ। सूक्तिं समग्रीतु सजुमेव लक्ष्मीं श्रीरङ्गराजमहिषी मधुरैकटाक्षै। वैदग्धवर्णगुणकुम्भनगौरवैर्यां कण्डूलकर्णगवरा कवयोगदयन्ती। पुण्ड्रमजं मकुटं सुन्नासं मन्दस्मितं मकरकुण्डलचारुगण्डं बिम्बाधरं बहुलदीर्घकृपाकटाक्षं श्रीवेङ्कटेशमुखमात्मनिसन्निधत्ताम्। सिन्दूरारुरविग्रहां त्रिणनां माणिक्यमौलिस्फुरत्तारानायकशेखरां स्मितमुखीम् आपीनवक्षोरुहां पाणिभ्याम् अलिपूर्णरत्नशतकां रतोत्पलं बिभ्रतीं सौम्यां रत्नघटस्थरक्तचरणां ध्यायेत् परेदम्बिकाम्। विमलपटी कमलकुटी पुस्तकरुद्राक्षस्यस्तहस्तपुटी कामाक्षी पक्ष्मलाक्षी कलितविपञ्ची विभासि वैरिञ्ची। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूधमुख्यं श्रीरामदूतं शिरसा नमामि। आपदामभर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। श्रीरामचन्द्रं सितपारिजातं सीतामुकाम्बरोचञ्चरीकः समस्तकल्याणगुणाभिरामः निरन्तरं मङ्गलमातनोतु। जयतु जयतु देवो देवकीनन्दनोऽयं जयतु जयतु कृष्णवृष्णो वंशीप्रदीपः। जयतु जयतु मेघश्यामलकोमलाङ्गो जयतु जयतु पृथ्वी वारणासो। वासुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरये। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। जयच्छद्बलो रामो लक्ष्मणस्य महाबल राजा जयतु सुग्रीवो राघवेनादिपालितः। दासोऽहं कौसलेन्द्रश्च रामश्च क्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः। न रावणसहस्रम्भे युद्धे प्रतिफलं भवेत्। शिलाभिस्तु प्रहतपादपैः सहस्र अर्द्वैतां पुरीं लङ्का विमैच्यत मैथिलीं। समुद्रार्तो गमिष्यामि हिंसां सर्वरक्षसाम्। ओं गजाननाय नमः। ओं गणाध्यक्षाय नमः। ओं विघ्नराजाय नमः। ओं विनायकाय नमः। ओं द्वैमातुराय नमः। ओं द्विमुखाय नमः। ओं प्रमुखाय नमः। ओं सुमुखाय नमः। ओं कृतिने नमः। ओं सुप्रदीपाय नमः। ओं सुखनिधये नमः। ओं सुराध्यक्षाय नमः। ओं सुरारिघ्नाय नमः। ओं महागणपतये नमः। मान्याय नमः। ओं महाकालाय नमः। ओं महाबलाय नमः। ओं हेरम्भाय नमः। ओं लम्बजठराय नमः। ओं हर्स्वग्रीवाय नमः। ओं महोदराय नमः। ओं महोत्कटाय नमः। ओं महावीराय नमः। ओं मन्त्रिणे नमः। ओं मङ्गलसुस्वराय नमः। ओं प्रमदादाय नमः। ओं प्रथमाय नमः। ओं प्रज्ञाय नमः। ओं विघ्नहर्त्रे नमः। ओं विघ्नहन्त्रे नमः। ओं विश्वनेत्रे नमः। ओं विराटपतये नमः। ओं श्रीपतये नमः। ओं वाक्पतये नमः। ओं शृङ्गारिणे नमः। ओं आश्रितवत्सलाय नमः। ओं शिवप्रियाय नमः। ओं शीघ्रकारिणे नमः। ओं शाश्वताय नमः। ओं भवाय नमः। ओं बलोद्दिताय नमः। ओं भावात्मजाय नमः। ओं पुराणपुरुषाय नमः। ओं पुष्णवे नमः। ओं पुष्करोक्षितवारिणे नमः। ओं अग्रगम्याय नमः। ओं अग्रपूजाय नमः। ओं अग्रगामिने नमः। ओं नेतकृते नमः। ओं चामीकरप्रभाय नमः। ओं चामीकरप्रभाय नमः। ओं सर्वाय नमः। ओं सर्वोऽप्यासाय नमः। ओं सर्वकर्त्रे नमः। ओं सर्वनेत्रे नमः। ॐ सर्वसिद्धप्रदाय नमः। ॐ सर्वसिद्धये नमः। ॐ पञ्चहस्ताय नमः। ॐ पार्वतीनन्दनाय नमः। ॐ प्रभवे नमः। ॐ कुमारगुरवे नमः। ॐ अक्षुभ्याय नमः। ॐ कुञ्जरासुरभञ्जनाय नमः। ॐ प्रमोदाय नमः। ॐ मोदकप्रियाय नमः। ॐ कान्तिमते नमः। ॐ धृतिमते नमः। ॐ कामिने नमः। ॐ कपर्दिवनप्रियाय नमः। ॐ ब्रह्मचारिणे नमः। ॐ ब्रह्मरूपिणे नमः। ॐ ब्रह्मविद्यादिदानुभवे नमः। ॐ जिष्णवे नमः। ॐ विष्णुप्रियाय नमः। ॐ भक्तजीविताय नमः। ॐ जितमन्मदाय नमः। ॐ ऐश्वर्यकारकाय नमः। ॐ जायसे नमः। ॐ यक्षरकिन्नरसेविताय नमः। ॐ गङ्गासुताय नमः। ॐ गणाधीशाय नमः। ॐ गम्भीरनिनदादाय नमः। ॐ वटवे नमः। ॐ अभीष्टवरदाय नमः। ॐ ज्योतिषये नमः। ॐ भक्तनिधये नमः। ॐ भावगम्याय नमः। ॐ मङ्गलप्रदाय नमः। ॐ अव्यक्ताय नमः। ॐ अप्राकृतपराक्रमाय नमः। ॐ सत्यधर्मिणे नमः। ॐ सकये नमः। ॐ सरसाम्बुनिधये नमः। ॐ महेशाय नमः। ॐ दिव्यङ्गाय नमः। ॐ मणिकिङ्किणीमेघलाय नमः। ॐ समस्तदेवतामूर्तये नमः। ॐ सहिष्णवे नमः। ॐ सतोदिताय नमः। ॐ विघातकारिणे नमः। ॐ विश्वगृषे नमः। ॐ विश्वरक्षकृते नमः। ॐ कल्याणगुरवे नमः। ॐ उन्मत्तवेषाय नमः। ॐ समस्तजगदाधाराय नमः। ॐ सर्वैश्वर्यप्रदायकाय नमः। ॐ अक्रान्तचिदच्चिदप्रभवे नमः। ॐ श्रीविघ्नेश्वराय नमः। ॐ वरसिद्धिविनायकस्वामिने नमः। सङ्कटनाशगणेशस्तोत्रम्। नारद उवाच। प्रणम्य शिरसा देवं गौरीपुत्रीं विनायकं भक्तावासं स्मरे नित्यम् आयुर्कामार्धसिद्धये। प्रथमं वक्त्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजभक्तं चतुर्दकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तदाष्टमं नवमं पालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यायं पठेन्नरं न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेद्गणपतिस्तोत्रं षड्भिर्मासं फलं लभेत् संवत्सरेण सिद्धं च लभते नात्र संशया। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीम्। ध्यानं धवलवपुषम् इन्दोर्मण्डले सन्निविष्टं भुजगवलयहारं भस्मदिग्धाङ्गमीशं मृगयपरशुपाणिं चारुचन्द्रार्धमौलिं हृदयकमलमध्ये सन्ततं चिन्तयामि। श्रीरस्तु। श्रीशिवाष्टोत्तरशतनामस्तोत्रम्। शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्व कट्वङ्गी विष्णुवल्लभः शपि विष्णुम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवशर्वश्रीलोकेश स्थितिकण्ठः शिवाप्रियः उग्रः कपाली कामारी अन्धकासुरसूदनः गङ्गाधरो ललाटाक्षः कालः कृपानिधिः भीमः परशुहस्तच्च मृगपाणी जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मो धूलितविग्रहः सामप्रियः सर्वमयस्त्रयमूर्तिरणीश्वरः सर्वज्ञ परमात्मञ्च सोमसूर्याग्निलोचनः हविरज्ञमयः सोमः पञ्चवक्तः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षो गिरिशो नगः भुजङ्गभूषणो भर्गो गिरिधन्वी गिरिप्रियः कृत्तिवासः पुराराति भगवान् प्रमदाधिपः मृत्युञ्जय सूक्ष्मतनुजगद्व्यापी जगद्गुरु व्योमकेशो महासेन जनकच्चारुविक्रमः रुद्रो भूतपतिस्तानुरनिर्भगद्दिगम्बरः अष्टमूर्तिरणीकात्मसात्विकशुद्धविग्रह शाश्वत कण्डपरशु अगजः पाशविमोचकः। मूढः पशुपतिर्देवो महादेवो व्योयो हरिः पूषदन्तभिदव्यग्रो दक्षाध्वरहरोहर भगनेत्रभिदव्यक्तसहस्राक्षः सहस्रपात् अपवर्गप्रदोऽनन्तस्तारकपरमेश्वरः। एवं श्रीशम्भुदेवस्य नाम्नामाष्टोत्तरं शतं श्रीशिवाष्टोत्तरशतनामसोक्तं समाप्तम्। नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय। मन्दाकिनी सलिलचन्दनचर्चिताय नन्दीश्वर प्रमदनाद महेश्वराय मन्दारमुख्य बहुपुष्पसुपूजिताय तस्मै मकाराय नमः शिवाय। शिवाय गौरीवदनारविन्द सूर्याय दक्षाध्वरनाशनाय श्रीनीलकण्ठाय वृषध्वजाय तस्मै शिकाराय नमः शिवाय। वसिष्ठकुम्भोद्भव गौतमादि मुनीन्द्रदेवाच्युतशेखराय चन्द्रार्कवैश्वानरलोचनाय तस्मै वकाराय नमः शिवाय। यक्षस्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय दिव्याय देवाय दिगम्बराय तस्मै यकाराय नमः शिवाय। शिवपञ्चाक्षरी स्तोत्रं यं पठते शिवे सन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते। नरत्वं देवत्वं नगमगमृगत्वं मशकता पशुत्वं कीटत्वं बहुदिव्यगत्वादिजननां सदा तत्पादाब्जस्मरणपरमानन्दलहरी विरासत्रं चेद्ध्रुव किं तेन वपुषा। सदा मोहाटव्यां चरति युवतीनां कुचगुरौ नटत्याशा शाखास्वटितजटितसत्वरमभीतं पपालिन् भिक्षो मे हृदयकपि अत्यन्तचपलां दृढं भक्त्वा बद्य शिवभवदिनं कुर्युक्तो यदि भवति शक्तिप्रभवतिं न चेदेवं देवो न कलकुशलं स्पन्दितुमपि अतः स्वामाराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं श्रोतुं वा कदमुकृतपुण्यं प्रभवति। अविद्यानामन्तस्तिमिरमिरद्वीपनगरी जडानां चैतन्यस्तबकमकरन्दश्रुतिजरि दरिद्राणां चिन्तामणिगुणनिका जन्मजलदौ निमग्नानां द्रंष्ट्रामुररिपुवराहस्य भवति। पुनः करिकलभकुम्भस्तननता परिक्षीणा मध्ये परिणतचरचन्द्रवदना धनुर्बाणं पाशं शृणिमपि दधाना करतलै पुरस्तादस्तानः पुरमदितुरहोरपुरुषिका। शरज्योत्स्नां शुद्धां शशियुतजटाजूटमकुटां वरत्रासत्रानस्फुटिकगुटिका पुस्तककरां सकृन्नत्वा नत्वा कदमिव सतां सन्निदधते मधुक्षीरा द्राक्षा मधुरी मधुरीनः फणितयः। दुनोतु ध्वान्तं नस्तुलितदलितेन्दीवरवनं गणस्तिग्लं श्लिक्ष्णं चिकुरनिकुरम्बं तव शिवे यदीयं सौरभ्यं सहजमुपलद्वां सुमनसो वसं तस्मिन् मन्ये वलमदनवाटीविटपिनां दृशाद्राही यस्यद्धरदलितनीलोत्पलरुचा दवीयांसं दीनं स्नपय कृपया मामपि शिवे। अनेनायं धन्यो भवति न च ते हानिर्यता वनेव हन्मेव समकरनिपातो हिमकरः। ॐ नमः शिवाय। ॐ नमः शिवाय। ॐ नमः शिवाय। अरुणाचल शिव अरुणाचल शिव अरुणाचल शिव अरुण शिवा।